प्राणे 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 दत्तप्रयाणे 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 मुषितदिशि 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 दृशि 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 त्यक्तसारे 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 शरीरे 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 मत्यां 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 व्यामोहवत्यां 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 सतमसि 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 मनसि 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 व्याहते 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 व्याहृते च व्याहृते च व्याहृते च चक्र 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 अन्तर्वर्ती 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 मृत्युप्रति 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 भयं भयं भयम् उभय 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 आकारचित्रम् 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 पवित्रम् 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 तेजः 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 तत् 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 तिष्ठताम् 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 वः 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 त्रिदश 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 कुलधनम् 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 त्रीक्षणम् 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 तीक्ष्ण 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 दंष्ट्रम् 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 प्राणे दत्तप्रयाणे प्राणे दत्तप्रयाणे प्राणे दत्तप्रयाणे मुषितदिशि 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 दृशि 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 त्यक्तसारे शरीरे त्यक्तसारे शरीरे त्यक्तसारे शरीरे मत्यां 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 व्यामोहवत्यां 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 सतमसि मनसि सतमसि मनसि सतमसि मनसि व्याहते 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 व्याहृते च व्याहृते च व्याहृते च चक्रान्तर्वर्ति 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 मृत्युप्रतिभयम् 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 उभयाकार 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 चित्रम् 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 पवित्रम् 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 तेजस्तत् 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 तिष्ठताम् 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 तेजस्तत्तिष्ठताम् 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 वः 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 त्रिदश कुलधनम् त्रिदश कुलधनम् त्रिदश कुलधनम् त्रीक्षणम् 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 तीक्ष्णदंष्ट्रम् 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 प्राणे दत्तप्रयाणे मुषितदिशि दृशि त्यक्तसारे शरीरे प्राणे दत्तप्रयाणे
मुषितदिशि दृशि त्यक्तसारे शरीरे प्राणे दत्तप्रयाणे मुषितदिशि दृशि त्यक्तसारे शरीरे मत्यां व्यामोहवत्यां सतमसि मनसि व्याहते व्याहृते च मत्यां व्यामोहवत्यां सतमसि मनसि व्याहते व्याहृते च मत्यां व्यामोहवत्यां सतमसि मनसि व्याहते व्याहृते च चक्रान्तर्वर्ति मृत्युप्रतिभयम् उभयाकारचित्रं पवित्रम् चक्रान्तर्वर्ति मृत्युप्रतिभयम् उभयाकारचित्रं पवित्रम् चक्रान्तर्वर्ति मृत्युप्रतिभयम् उभयाकारचित्रं पवित्रम् तेजस्तत्तिष्ठतां वः त्रिदशकुलधनं तीक्ष्णं तीक्ष्णदंष्ट्रम् तेजस्तत्तिष्ठतां वः त्रिदशकुलधनं तीक्ष्णं तीक्ष्णदंष्ट्रम् तेजस्तत्तिष्ठतां वः त्रिदशकुलधनं तीक्ष्णं तीक्ष्णदंष्ट्रम् प्राणे दत्तप्रयाणे मुषितदिशि दृशि त्यक्तसारे शरीरे मत्यां व्यामोहवत्यां सतमसि मनसि व्याहते व्याहृते च चक्रान्तर्वर्ति मृत्युप्रतिभयम् उभयाकारचित्रं पवित्रम् तेजस्तत्तिष्ठतां वः त्रिदशकुलधनं तीक्ष्णं तीक्ष्णदंष्ट्रम्